Hi, this is Raket Raghava. Please like and subscribe Brahmana Sankshema Vedika YouTube channel. सर्व संकल्प सन्यासी योगारूढस्तदोच्यते उद्धरेणात्मनात्मानमवसादयेत् आत्मैकात्मनो बन्धो आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनार्जितः अनात्मनस्तु शत्रुभ्येतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु समानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः स्वप्नमित्यादुदासीनः मध्यस्थद्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निरासीर परिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नातुचितं नातिनीचं जैराजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासन्